विद्यालये पाठे अपि तत् न पर्याप्तम्। समूहं गत्वा अन्येषां वेदनां ज्ञात्वा तेषां कृते किं करणीयम् इति ज्ञात्वा तत् कृत्वा एव वयं विद्याभ्यासस्य पूर्तीकरणं कुर्मः। एवमेव विकासः कुर्वन्ति। मनुष्यः समूहजीवी अस्ति। अतः यदि तस्य विकासः भवेत् तर्हि निश्चयेन समूहे किं प्रचलति, समूहस्य समस्या प्रभावः तत्र अहं किं कर्तुं शक्नोमि इति सर्वं सः चिन्तयेत्, सः कुर्यात् च। अतः वयं सर्वे छात्राः भारतस्य विश्वस्य च घटनायां सामूहिकसेवने अस्माकं योगदानम् अतिमहत्तरं भवति। वयं सर्वेपि जानीमः छात्राः एवम् आरोग्यदृढगात्राः। तेषाम् आरोग्यं, तेषां जीवनं सर्वं समूहस्य निमित्तं समर्पणीयं भवति। NSS इत्यादि संघटनाः सन्ति। ते किं किं कार्यं कुर्वन्ति? वयोजनानां सेवनं, छात्राणां कृते एव साम्पत्तिक पार्श्वविभागानां कृते बहूनि कार्याणि एतादृश संघटनाः कुर्वन्ति। वयं सर्वे एकं सुभाषितं श्रुतवन्तः। आचार्यात् पादमादत्ते पादं शिष्यं स्वमेधया पादं स ब्रह्मचारिभ्यां पादं कालक्रमेण च। आचार्य वयं किञ्चित् पठामः, ब्रह्मचारिभ्यां वयं किञ्चित् पठामः, अन्यत् किम् अस्ति तद् वयं सामूहिकसेवनतः समाजं गत्वा कार्यं कृत्वा एव वयं पठामः। अन्यथा गृहम् उपविश्य पाठं पठित्वा कदापि वयं पठामः। एवमेव वयम् इदानीं समूहे पश्यामः, बहवः समस्याः सन्ति। इदानीं वयं सर्वेपि जानीमः, केरळेषु प्रलयम् आसीत्। प्रलयानन्तरे केरळे तस्य पुनःसृष्टौ युवकाः एव अधिकाः तत्र कार्यं कृतवन्तः। तद् अतीव सन्तोषस्य विषयः। अतः एतादृश कार्येषु अन्येषां सङ्कटं ज्ञात्वा तद् अस्मदपि दुःखमिति विचिन्त्य तादृशानि कार्याणि करणीयम्। अतः समाजसेवनमेव अस्माकं लक्ष्यं, राष्ट्रसेवनमेव अस्माकं लक्ष्यमिति विचिन्त्य वयम् अग्रे गच्छामः। अस्माकं सर्वेषामपि चिन्ता भवति, सामूहिक अपचयः अस्ति। अत्र वयं किं कर्तुं शक्नुमः, कथमेतस्य परिवर्तनं कर्तुं शक्नुमः इति सर्वदा वयं चिन्तयामः। तत्रापि कार्यः युवकाः एव कर्तुम् इच्छन्ति। ते एव तदर्थं तेषाम् आरोग्येण, तेषां वाक्सामर्थ्येन, तेषां विद्याभ्यासं ये ते पठितवन्तः तद् उपयुज्य सामूहिकसेवनं कर्तव्यं, तद् अनिवार्यमेव। सामूहिक अपचयस्य हेतुः वयमेव इति सर्वदा स्मरणीयमस्ति। भूतकालस्य परिपाकः एव अद्यतने स्थितिः इत्यतः भावि भारतं संसृष्टौ वयं सर्वदा समर्थाः भवेत्। अतः वयं युवकाः, वयं छात्राः समाजसेवनेन पदेन पदं मिलित्वा राष्ट्रस्य संसृष्टौ भागभागित्वं स्वीकुर्मः इति एवं गत्वा अहं विरमामि। धन्यवादः।